श्रीगुरुभ्यो नमः। स्वागतं सर्वेभ्यः। सरस्वती स्वादु तदर्थवस्तु इत्यस्यां कारिकायां ये विशिष्टाः शब्दाः सन्ति तद्विषये किञ्चित् पश्यामः। प्रथमतया सरस्वती इति अस्ति। पूर्वस्मिन् पाठेपि किञ्चित् दृष्टमस्माभिः एतद्विषये, तथापि किञ्चित् विस्तृततया इदानीं पश्यामः। सरस् शब्दः समुद्रस्य सरसः नाम सरोवरस्य वा वाचकः भवति। लक्षणया अत्र ज्ञानसमुद्रः इत्यर्थः लभ्यते। मतुप् ङीप् प्रत्ययौ सरस्वती शब्दनिष्पत्तौ भवतः। तथा अमरकोशेऽपि उक्तं ब्राह्मी तु भारती भाषा गीर्वाग्वाणी सरस्वती व्याहार उक्तिर्लपितं भाषितं वचनं वचः इति। एतेषां प्रयोगः क्वचित् वाग्देवतायाः कृते, क्वचिच्च वाचः कृते भवति। काव्यप्रकाशेऽपि एवं प्रयुक्तमस्ति, कवेः भारती जयति इति। अत्र वाचः कृते प्रयोगः अस्ति, कवेर्भारती जयति इत्यत्र। सरस्वती नाम्नी काचन नदी अपि प्रसिद्धा वर्तते। एषा च नदी अन्तर्वाहिनी वर्तते, बहिः न दृश्यते। कवीनां वाणी अपि अर्थवस्तु अन्तः वहति। अतः अस्यां कारिकायां कविवाणी सरस्वती नदी तुल्या भवति इति अर्थः वक्तुं शक्यः। इदानीं सरस्वती इति शब्दः केषां सरस्वती इति पृष्टे सति कवीनां सरस्वती इति उत्तरं भवति। कविः इत्यस्य अर्थः कः? कौति शब्दायते विमृशति वा रसभावादिकम् इति कविः। एवं इंदु मंदानिल इत्यादीनां भावानां या वर्णना, कीदृशी वर्णना? लोकोत्तरवर्णना, लोकस्वभावातिलङ्घिनी वर्णना। तत्र निपुणः कविः। एतदेव उक्तं मम्मटाचार्येण, लोकोत्तरवर्णना निपुणकविकर्म काव्यम् इति। तेन लोकोत्तरवर्णना निपुणः कविः इति सिद्ध्यति। काव्यानुशासनेऽपि कविपदार्थः एवं वर्णितः। प्रज्ञा नवनवोन्मेषशालिनी प्रतिभामता तदनुप्राणनाजीवद् वर्णना निपुणः कविः इति। महाकविः कल्पान्तरस्थायी काव्यस्य प्रणेता। भर्तृहरिः नीतिशतके वदति, जयन्ति ते सुकृतिनो रससिद्धाः कवीश्वराः नास्ति येषां यशः काये जरामरणजं भयम्। तेषां शरीरं यद्यपि नश्यति तथापि तैः प्रणीतानां काव्यानां रूपेण ते अमराः भवन्ति कवयः। तेषां कवीनां सरस्वती स्वर्गफलं कीर्तिम् आतन्वती काव्यबन्धस्य प्रतिष्ठापिका वाणी भवति। काव्यालङ्कारसूत्रे एवमुक्तमस्ति, आधानोद्धरणे तावत् यावद्दोलायते मनः
पदानां स्थापिते स्थैर्ये हन्त सिद्धा सरस्वती। कविः काव्ये उचितानि पदानि निबद्धुं प्रथमम् एकं पदं निधाय पश्यति। तेन पदेन असन्तृप्तः सन् तत्पदं निष्कास्य पदान्तरं तत्र स्थापयति। एवं वारं वारम् आधान उद्धरणे कृत्वा अन्ते यदा सन्तृप्तः भवति तदा सरस्वती सिद्धा भवति इत्यर्थः। सर्वेषां कवीनाम् एवमेव भवति इति न। प्रायः कालिदासादीनां सिद्धकवीनां, वाल्मीकिकालिदासादीनां ते तु सिद्धाः कवयः भवन्ति। तेषां तु प्रायः एवम् आधान उद्धरणादिकस्य आवश्यकता नास्ति इति भाति। स्वयमेव शब्दाः, योग्याः शब्दाः, रसाभिव्यक्तौ समर्थाः शब्दार्थाः अहमहमिकया आगच्छन्ति। तथापि काव्यालङ्कारसूत्रे वामनेन एवम् उक्तमस्ति। एवं भवति कवीनां सरस्वती। इदानीं प्रतिभाशब्दस्य किञ्चित् विवरणं पश्यामः। पूर्वं दृष्टमस्माभिः नवनवोन्मेषशालिनी प्रज्ञा प्रतिभा। प्रज्ञा नाम बुद्धिः। यस्याः बुद्धिः क्षणे क्षणे नवेन नवेन उन्मेषेण प्रकाशेन विद्योतयन्ती सती काव्यजगति प्रकाशते, सा प्रतिभा इति कथ्यते। सा विशिष्टा भवति। यदा रसावेशवैषद्यसौन्दर्यकाव्यनिर्माणक्षमा भवति। ध्वन्यालोकलोचने एवमुक्तं, प्रतिभा अपूर्ववस्तुनिर्माणक्षमा प्रज्ञा इति। अपूर्ववस्तुनिर्माणक्षमा इत्यस्य शब्दस्य द्विधा अर्थः भवति। अपूर्वतया पूर्वस्य वस्तुनः निर्माणे क्षमा या प्रज्ञा, सा प्रतिभा इति एकः अर्थः। नाम पूर्वं विद्यमानं वस्तु नूतनतया उपवर्ण्य कथयितुं या प्रज्ञा समर्था भवति सा प्रतिभा इत्यर्थः। इदानीं यथा रामायणे वर्तमानमेव वस्तु आदाय नूतनतया उपवर्ण्य रघुवंशं रचितवान् कालिदासः। एतादृशं सामर्थ्यमुच्यते प्रतिभा इति एकः अर्थः। अत्र पूर्वं यद्वस्तु विद्यते तस्य तथा प्रतिपादने सौन्दर्यं न भविष्यति। नाम यदस्ति तदेव प्रतिपादयति चेत् को भेदः तस्य एतस्य च। अतः पूर्वं यद्वस्तु अस्ति तत् तथैव प्रतिपादनं न क्रियते कविना। तर्हि किं क्रियते? स्वकीयया प्रतिभया नूतनतया उपवर्ण्य कविः तत्र सौन्दर्यं सन्निवेशयति। ध्वन्यालोकलोचनस्य आरम्भे अभिनवगुप्तेन प्रस्तुते मङ्गलपद्ये एवमस्ति, जगद्ग्रावप्रख्यं निजरसभरात् सारयति च इति। द्वितीयपादे प्रतिभायाः इदमेव वैशिष्ट्यं कथितमस्ति। ग्रावप्रख्यं, ग्रावा नाम एतद्यत् पाषाणखण्डः भवति, जगत् तथा भवति, नीरसं भवति। तदेव कविः रससन्निवेशेन सारयति, सारं पूरयति। अर्थात् कविवाक्यैः प्रतीयमानं जगत् रसभरम् अनुभूयते। तदेव जगत् यदि कविवाक्यैः न प्रतीयते अपि तु व्यावहारिकैः वाक्यैः प्रतीयते अथवा यथार्थतः प्रत्यक्षं पश्यति तर्हि नीरसम् अनुभूयते। अपूर्ववस्तुनिर्माणक्षमा इत्यस्य द्वितीयः अर्थः एवमस्ति, अपूर्वस्य नूतनस्य पूर्वम् अविद्यमानस्य वस्तुनः अर्थस्य
निर्माणे समर्था या प्रज्ञा सा प्रतिभा इति उच्यते इति द्वितीयः अर्थः। अस्मिन्नेव अर्थे प्रज्ञां नवनवोन्मेषशालिनीं प्रतिभां विदुः इति उक्तमस्ति। अस्मिन् अर्थे कविः जगति पूर्वम् अविद्यमानमेव वस्तु वर्णयति। ध्वन्यालोकलोचनस्य प्रारम्भे अपूर्वं यद्वस्तु प्रथयति विना कारणकलाम् इति अभिनवगुप्तेन प्रस्तुतस्य मङ्गलपद्यस्य प्रथमपादस्य अयमेव अर्थः निर्दिष्टः। लोके अविद्यमानं वस्तु कविः स्वयं प्रथयति। इयमपि अपूर्ववस्तुनिर्माणक्षमा प्रतिभा वर्तते। देव्याः वाणी द्विधा भवति। एका केवला प्रज्ञा, अपरा प्रतिभा। तत्र प्रज्ञया शास्त्रस्य उत्पत्तिः भवति, प्रतिभया काव्यस्य उत्पत्तिः। अत एव एवमुच्यते द्वे वर्त्मनि गिरां देव्याः शास्त्रं च कविकर्म च प्रज्ञोपज्ञं तयोराद्यं प्रतिभोद्भवमन्तिमम् इति। इयं च प्रतिभा प्रत्यग्रा दृष्टिः उच्यते। अर्थं प्रतिभाति प्रकाशते इति प्रतिभा। अर्थश्च काव्यात्मभूतः रसादिरूपः। रसादिरूपम् अर्थं प्रति या बुद्धिः भाति प्रकाशते सा बुद्धिः प्रतिभा इत्युच्यते। काव्यानुशासनेऽपि एवमेव उक्तं प्रज्ञा नवनवोन्मेषशालिनी प्रतिभा मता इति। काव्यप्रकाशे इदमेव तत्त्वं मम्मटः शक्तिशब्देन उक्तवान्। शक्तिः कवित्वबीजरूपः संस्कारविशेषः इति। एवं कारयित्री भावयित्री इति उभयविधां शक्तिं धारयन्ती कविहृदयसन्निहिता या रसावेशवैशद्यसौन्दर्यमयं किमपि लोकातिशायी काव्यम् उपस्थापयति सा प्रतिभा इति फलति।